ஸ்ரீ குருபியோ நமஹ. அனைவருக்கும் நமஸ்காரம். இன்று வெள்ளிக்கிழமை ஏகாதசி மற்றும் விஷ்ணுபதி புண்ணியகாலம் இணைந்த அற்புதமான நாள். இந்த தினத்தில் நாம் ஆதிசங்கர பகவத்பாதால் அருளிய மாங்கல்ய பலம் தரும் மகத்தான ஸ்லோகம் ஸ்ரீ கல்யாண விருஷ்டி ஸ்தவம் பாராயணம் செய்யலாம். இதில் ஷோடசி ஸ்ரீ வித்யாவின் மூல மந்திரத்தின் ஒவ்வொரு எழுத்தின் அடிப்படையில் இந்த ஸ்தோத்திரத்தில் 16 ஸ்லோகங்கள் உள்ளன. கல்யாண விருஷ்டி ஸ்தோத்திரம் அல்லது ஷோடசி கல்யாண ஸ்தோத்திரம் என்றும் அல்லது கல்யாண விருஷ்டி ஸ்தவம் என்று அழைக்கப்படும் இந்த ஸ்துதியானது தீர்க்க சௌமாங்கல்யம் தரவல்லது. 3 முறை ஹ்ரீங்கார மந்திரமுள்ள இந்த அற்புத ஸ்தோத்திரத்தை தினம் சொல்பவர்க்கு மன்னனும் வசப்படுவான். இந்த ஸ்தோத்திரத்தை தொடர்ந்து பாராயணம் செய்பவரது இல்லத்தில் செல்வம் நீண்ட காலம் நிலைத்திருக்கும். வாழ்வின் அனைத்து பிரச்சனைகளும் நீங்கி மகிழ்ச்சியும் பலமும் கிடைக்கும். அறிவின் கலைகளின் தெய்வமான ஸ்ரீ சரஸ்வதி தேவி தெளிவான சிந்தனையையும் ஆழ்ந்த அறிவையும் புத்திசாலித்தனத்தையும் நீண்ட ஆயுளையும் அருள்வாள் என்பதாக அமைந்துள்ளது. அடுத்து நாம் இன்று ஏகாதசி விஷ்ணுபதி இணைந்த இந்த நன்னாளில் ஸ்ரீ ஆர்த்தத்ராண பராயண நாராயண ஸ்தோத்திரம் சொல்லலாம். இது துன்பத்தில் இருப்பவர்களை காக்கும் சக்தி வாய்ந்த ஸ்துதி. இந்த ஸ்தோத்திரத்தின் வரிகள்ல என்ன சொல்லப்பட்டிருக்கு? பிரகலாதனிடம் எங்கே உன்னு ஹரி என்று கேட்ட ஹிரண்யகசிபுவின் முன் தூணிலிருந்து வெளிப்பட்டு தனது நகங்களால் அசுரனது மார்பை பிளந்து தனது பக்தன் மேல் கொண்ட அன்பை வெளிப்படுத்திய ஆர்த்தத்ராண பராயணராகிய நாராயணனே எனது கதி என்பதாகவும், பயத்தினால் சரணடைய வந்த விபீஷணனுக்கு அபயம் அளித்து இலங்கையின் ஆட்சியை அவனுக்கு வழங்கிய ஆர்த்தத்ராண பராயணராகிய நாராயணனே எனது கதி என்றும், துச்சாதனனால் துகிலுரியப்பட்டு சபையில் அவமானப்பட்ட போது கிருஷ்ணா அச்சுதா என்று அலறிய திரௌபதிக்கு அக்ஷயமாக குறைவில்லாமல் வஸ்திரங்களை வழங்கி மானம் காத்த நாராயணனே என்றும், முதலையின் பிடியில் சிக்கி தவித்த கஜேந்திரன் என்னும் யானை ஆதிமூலமே என்று அழைத்த போது உடன் வந்து முதலையை கொன்று யானையை காத்தவர் அந்த ஆர்த்தத்ராண நாராயணனே என்று ஆபத்தில் இருப்போருக்கு அபயம் அளிப்பதாக அமைந்துள்ளது இந்த ஸ்தோத்திரம். இந்த ஸ்தோத்திரத்தை மனமுருகி பாராயணம் செய்வதன் மூலம் மன அமைதி கிடைக்கும், தீமைகள் துஷ்ட சக்திகள் விலகும், உடல் ஆரோக்கியம் மேம்படும். குறிப்பாக தீர்க்க முடியாத துயரங்கள் துன்பங்கள் இருப்பவர்கள் இதை பாராயணம் செய்வது சிறப்பு என்று சொல்லப்பட்டுள்ளது. நாம ஸ்தோத்திரத்தை பார்க்கலாம். கல்யாண விருஷ்டி ஸ்தவம். அத கல்யாண விருஷ்டி ஸ்தவஹ. கல்யாண விருஷ்டி பிரிவாமிருத பூரிதாபிஹி லக்ஷ்மீ ஸ்வயம் வரணமங்கலதீபிகாபிஹ சேவாபிரம்ப தவ பாத சரோஜமூலே நாகாரி கிம் மனசி பாக்யவதாம் ஜனானாம் ஏதாவதேவ ஜனனி ஸ்பிருகணீயமாஸ்தே त्वद्वन्दनेषु सलिलस्थगिते च नेत्रे सान्निध्यमुद्यदरुणायुतसोदरस्य त्वद्विग्रहस्य परया सुदया प्लुतस्य ईशत्वनामकलुषा कतिवान सन्ति ब्रह्मादयः प्रतिभवं प्रलयाभिभूताः एकः स एव जननि स्थिरसिद्धिरास्ति यः पादयोस्तव सकृत् प्रणतिं करोति लब्ध्वा सकृत् त्रिपुरसुन्दरि तावकीनं कारुण्यकन्दलितकान्तिभरं कटाक्षं कन्दर्पकोटिसुभगास्त्वयि भक्तिभाजक सम्मोहयन्ति तरुणीर्भुवनत्रयेऽपि ह्रीङ्कारमेव तव नाम गृह्णन्ति वेदाः। मातस्त्रिकोणनिलये त्रिपुरे त्रिनेत्रे त्वत्संस्मृतौ यमभटाभिभवं विहाय दीव्यन्ति नन्दनवने सकलोकपालैः हन्तुः पुरामदिगलं परिपीयमानः क्रूरः कथन्न भविता गरलस्य वेगः नाश्वासनाय यदि मातरिदं तवार्धं देहस्य शश्वदमृताप्लुतशीतलस्य। सर्वज्ञतां सदसि वाक्पटुतां प्रसूते देवि त्वदङ्घ्रिसरसीरुहयोः प्रणामः। किञ्च स्फुरन्मकुटमुज्ज्वलमातपत्रं द्वे चामरे च महतीं वसुधां ददाति कल्पद्रुमैरभिमतप्रतिपादनेषु कारुण्यवारिधिभिरम्ब भवत्कटाक्षैः आलोकयत्रिपुरसुन्दरि मामनाथम्। त्वय्येव भक्तिभरितं त्वयि बद्धतृष्णं हन्तेतरेष्वपि मनांसि निधाय चान्ये भक्तिं वहन्ति किल पामरदैवतेषु त्वामेव देवि मनसा समनुस्मरामि त्वामेव नौमि शरणं जननि त्वमेव लक्ष्येषु सत्स्वपि कटाक्षनिरीक्षणानाम् आलोकयत्रिपुरसुन्दरि मां कदाचित् नूनं मया तु सदृशः करुणैकपात्रं जातो जनिष्यति जनो न च जायते वा। ह्रीं ह्रीमिति प्रतिदिनं जपतां तवाक्यां किं नाम दुर्लभमिह त्रिपुराधिवासि माला किरीटमदवारणमाननीया तान् सेवते वसुमती स्वयमेव लक्ष्मीः। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरोरुहाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरणिशं कलयन्तु नान्यम्। कल्पोपसंहृतिषु कल्पितताण्डवस्य देवस्य खण्डपरशुः परभैरवस्य पाशाङ्कुशैक्षवशरासनपुष्पबाण सा साक्षिणी विजयते तव मूर्तिरेका लग्नं सदा भवतु मातरिदं तवार्धं तेजः परं बहुलकुङ्कुमपङ्कशोणं भास्वत्किरीटममृतां शुकलावतंसं मध्ये त्रिकोणनिलयं परमामृतार्द्रं ह्रीङ्कारमेव तव नाम तदेव रूपम् त्वन्नाम दुर्लभमिह त्रिपुरे गृह्णन्ति त्वत्तेजसा परिणतं वियदादिभूतं सौख्यं तनोति सरसीरुहसम्भवादेः ह्रीङ्कारत्रयसम्पुटेन महता मन्त्रेण सन्दीपितं स्तोत्रं यः प्रतिवासरं तव पुरो मातर्जपेन्मन्त्रवित् तस्य क्षोणिभुजो भवन्ति वशगा लक्ष्मीश्चिरस्थायिनी वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः वाणी निर्मलसूक्तिभारभरिता जागर्ति दीर्घं वयः। इति श्रीशङ्कर भगवत्पूज्यपादविरचितः श्रीकल्याणवृष्टिस्तवः। श्रीगुरुभ्यो नमः। श्री आर्तत्राण परायण नारायण स्तोत्रम्। ॐ प्रह्लादास्ति यदीश्वरो वद हरिः सर्वत्र मे दर्शय स्तम्भे चैव मिति ब्रुवन्तमसुरं तत्र विरासीत् हरिः वक्षस्तस्य विदारयन्निजनखैर्वात्सल्यमापादयत् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। श्रीरामात्र विभीषणो यमनगो रक्षोभयादागतः सुग्रीवानय पालयैनमधुना पौलस्त्यमेवागतम् इत्युक्त्वा भयमस्य सर्वविदितं यो राघवो दत्तवान् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। नक्रग्रस्तपदं समुद्धतकरं ब्रह्मादयो भूसुराः पाल्यन्तामिति दीनवाक्यकर्णं देवेष्वशक्तेषु यः मा भैषीरिति यस्य नक्रहणने चक्रायुधश्रीधरः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। भो कृष्णाच्युत भो कृपालय हरि भो पाण्डवानां सखे क्वासि क्वासि सुयोधनादपहृतां भो रक्ष मातुराम् इत्युक्तोऽक्षयवस्त्रसंवृततनुं योपालय द्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यः पादाब्जनखोदकं त्रिजगतां पापौखविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकम् पाषाणोऽपि यदङ्घ्रिपद्मरजसा शापान्मुनेर्मोचितः आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं चौतानपादिर्ध्रुवः दृष्ट्वा तत्सममारुरुक्षुरधृतो मात्रावमानं गतः यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। वात्सल्याथभयप्रदानसमयात् आर्तार्तिनिर्वापणाद् औदार्यात् अघशोषणादगणितश्रेयः पदप्रापणात् सेव्य श्रीपतिरेक एव जगतां एते भवन् साक्षिणः प्रह्लादश्च विभीषणस्य करिराट् पाञ्चाल्यहल्या ध्रुवः आर्ता विषण्णा शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्ति। इति श्री आर्तत्राणपरायण नारायण स्तोत्रम्। श्री गुरुभ्यो नमः। हरिः ओम्।